महागणाधिपतजेनवः महा नमः श्रीविष्णुरूपाय नमः शिवाय वागर्धाविवसंवृक्तौ वागर्धप्रतिपत्तये जगतः पितरौ वन्दे पार्वतीपरमेश्वरौ श्रीक्रोधिनामसंवत्सरमु दक्षिणायनमु शरदृतौ कार्तीकमासमु కృష్ణపక్షము చతుర్దశి స్థిరవాసరము ఈరోజు సనాతన పద్ధతిలో జన్మదినోత్సవం జరుపుకుంటున్న ఎవన్మందికి ఈరోజు సనాతన పద్ధతిలో వివాహ వార్షికోత్సవం జరుపుకుంటున్న యావన్మందికి వేదమాత యొక్క ఆశీస్సులు అనేక అనేక శుభాభివందనములు ఆశీర్వచనం ओम शतम् जीव शरदो वर्धमान इत्यपि निकबो भवते शतमिति शतम दीर्घवाजिरमरुत जेना वर्धयन्ति शतमेनमेव शतात्मानं भवते शतमनंदं भवते शतमैश्वर्यं भवते शतमिति शतम दीर्घवाजहु आयुर्दा अग्ने हविशोचुषाणो घृत प्रतीको घृतजो निरेधी घृतम् पेत्वा बधु चारुगव्यम् पितेव पुत्रमभिरक्षता दिवम् ओम् पिपाजसा पृथुना शोषुचा नाबाधस्वद्विषो सुशर्मणो बृहतः शर्मणि स्याभग्नेराहुंसुहवस्य प्रणीतौ आपो हिष्ठा मजोभवस्ता न ऊर्जेत धातना महिरणा जजक्षसे मोरसस्तस्य भाजजते हरा उषाते निवा तस्पा अरंगबा मभोजस्यक्षाया जनवा आपो आपोजनजथन मित्रस्कुंसृज्य पृथिवी भूमिषा सह सुत जातवेदसमिमी ईश्वा नरं विभु अयक्श्मा सकुंसृजा में प्रजाढ्य

शीते वाते पुनम् निवेत्याः क्षेमो राष्ट्रस्य शीतो वातः क्षेममेवावरुन्धे शतमानम् भवति शताजुःपुरुषः शतेन्द्रिय आयुष्येवेम् द्रिये प्रतिष्ठति निधजे कल्याणनिधये निधयेऽर्थिना श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्